नमो नमः महोदयः। सम्प्रति मधुलिका वर्मा नागता अस्ति। भारती द्विवेदी अपि अधुना प्रयुक्तं। सरलदैव समयेन भवतः। भवतु एकादश जनाः अभवन्। आं महोदय, प्रारम्भं कुर्मः। अस्यां 10-रूप्यकक्षायाम् अद्यतनं मङ्गलाचरणं कर्तुम् अहं हिमांशुकुमारमहोदयं निवेदयामि। एषः महोदयः गतवर्षे एव विनोबाभावे-विश्वविद्यालयतः स्नातकोत्तरं कृतवान् अस्ति। एषः तत्र परीक्षायां प्रथमेषु प्रथमः अस्ति, अतः इदानीं तत्रैव स्नातकोत्तरविभागे पाठयति। इदानीं महोदयं निवेदयामि। धन्यवादः। नमो नमः महोदय। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। इदानीं अस्याः 10-रूप्यकक्षायाः आरम्भे अहम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः। शोभनं, धन्यवादः। अस्माभिः दृष्टं यत् नायकेषु 8 सात्विकगुणाः भवन्ति। एते 8 ये सात्विकगुणाः सन्ति, तर्हि सत्त्वशब्दस्यापि व्याख्या मया कृता आसीत्। तर्हि सत्त्वजाः इति गुणाः सन्ति अथवा सात्विकाः गुणाः सन्ति, सत्त्वसम्भूताः गुणाः सन्ति। वस्तुतः एते ये गुणाः विवेचिताः सन्ति, ते मुख्यतया ये वीररसस्य नायकाः भवन्ति, तेषु एते विशेषरूपेण गुणाः भवन्ति। भवतु न, तर्हि एतेषां विवेचनं कृतम्। अधुना मया उक्तमासीत् यत् नायिकाभेदम् अहं त्यक्ष्यामि। तर्हि भवतु, नायिकाभेदं परित्यज्य नायिकायाः लक्षणादिकं नायिकाभेदादिकं परित्यज्य, परन्तु अग्रे नायिकानाम् अलङ्काराणां तेषाम् अलङ्काराणां विवेचनं कर्तुम् अहम् इच्छामि। यतोहि एषः विषयः बहु प्रसिद्धः विषयः नास्ति, अतएव तस्यापि ज्ञानं भवेत्। पुनश्च द्वितीया वार्ता अस्ति यत् मम ग्रन्थे एषः विषयः विवेचितः अस्ति, तर्हि मया श्रमः कृतः अस्ति, तस्य लाभः भवन्तः अपि प्राप्नुवन्तु इति, अतएव तं विषयं स्थापयितुम् इच्छामि। अत्र दशरूपके एते नायिकालङ्काराः योजितालङ्काराः इति उक्ताः। अत्र एते अलङ्काराः
योषित अलङ्काराः इति उक्ताः सन्ति। द्वितीय प्रकाशस्य 30तमे कारिकायां यौवने सत्त्वजा स्त्रीणाम् अलङ्कारास्तु विंशतिः। हाँ, सत्त्व इति शब्दः यः अस्ति तत्र त संयुक्तरूपेण भवेत्, डबल् त। कथं डबल् त? सत् प्लस् त्व, अतएव सत्त्व। एषः लघु विषयः अस्ति, परन्तु प्रायः जनाः अत्र दोषं कुर्वन्ति। यथा तत्त्व, तत्त्व, तर्हि तत्त्व अत्रापि डबल् त भविष्यति। तथैव अत्र सत्त्वजा सत्त्वसम्भूताः अलङ्काराः योषिताः सन्ति। तर्हि यौवने अर्थात् युवावस्थायामेव एते अलङ्काराः भविष्यन्ति। ते अलङ्काराः संख्यायां कति सन्ति? तत्र उक्तमस्ति यत् 20 अलङ्काराः। तेषां विवेचनं अग्रे अस्ति। 31, 32, 33 कारिकायां। तस्य विवेचनम् अग्रे अहं करिष्यामि। अत्र केवलम् उल्लेखं करोमि। ते सन्ति भावो भावस्थेला च तत्र संयोगा शोभाकान्तिश्च दीप्तिश्च माधुर्यं च प्रगल्भता औदार्यं धैर्यमित्येते सप्तभावाः अयस्मयाः। पुनः लीलाविलासो चित्तभ्रमः किल किञ्चितं मुट्टायितं मुट्टमितं विद्भोगोर्दयितं तथा विहितं चेति विज्ञेया दशभावाः स्वभावजाः। इत्थं योषित अलङ्काराः ये सन्ति तेऽपि अलङ्काराः त्रिधा विभक्ताः। तत्र त्रयः अलङ्काराः शरीरजाः उक्ताः सन्ति, सप्त अलङ्काराः अयत्नजाः उक्ताः सन्ति, 10 अलङ्काराः च स्वभावजाः उक्ताः सन्ति। तर्हि इत्थम् अत्र अलङ्काराणाम् उल्लेखः, नायिकालङ्काराणाम् उल्लेखः 10 रूपकारः द्वितीये प्रकाशे करोति। एतस्मिन् विषये मया स्वकीये अस्मिन् ग्रन्थे यद् विवेचनं कृतमस्ति तस्य केचन अंशाः अहं श्रावयितुमिच्छामि, यद्यपि एषः विषयः हिंदी भाषायां लिखितः अस्ति। अस्तु, तर्हि नायिकालङ्कार। नायक के सात्विक गुण की भांति नायिकाओं के कुछ सात्विक अलंकार होते हैं। नायिका नाम गुणः न, नायिका नाम कृते अलंकार। नायिका नाम कृते अलंकाराः भवन्ति, नायका नाम कृते गुणाः। शास्त्रकारों ने नायिकाओं के इन अलंकारों के परिगणन तथा उनके विवेचन में कुछ मत वैभिन्य भी प्रदर्शित किया है। मया तो 10 रूपकार मतम अधुना उल्लिखितम् पठितम्। अधुना विविधः ये अलंकार शास्त्रकाराः सन्ति ते कथम् एतस्मिन् विषये स्वमतं स्थापयन्ति इत्यस्य विवेचनम् अत्र अस्ति। भरत मुनि ने सत्व का विवेचन करने
नायिका के नाट्यालंकारों का वर्णन किया है। सह कथयति यत् एते नाट्यालंकारा यतो हि नाट्ये प्रयुक्ता भवन्ति अतएव तेषां नाम सह नाट्यालंकार इति। अतः प्रतीत होता है कि वे इन अलंकारों को सात्विक ही मानते हैं। शारदा तनय नायिका के अधिकांश अलंकारों को सात्विक मानते हुए कहते हैं कि लीला आदि भाव यद्यपि सात्विक नहीं है, किंतु क्षत्रिय न्याय से इन्हें सात्विक ही कहा जाएगा। जिस प्रकार छाताधारी लोग जा रहे हैं, छत्रिणः गच्छन्ति, कुन्ताः प्रविशन्ति, ऐसा प्रयोग आगच्छति, अर्थात कुंतधारिणः भालाधारिणः जनाः आगच्छन्ति, परन्तु मध्ये यदि कोऽपि कुन्तधारणं कृतवान् नास्ति तथापि तस्य बोधः तेन जायते। अतएव यथा वर्षाकाले सर्वे जनाः छत्रं नीत्वा गच्छन्ति, परन्तु यदि कोऽपि एतादृशः अपि अस्ति यः छत्रं नीत्वा नागच्छति, तथापि सामान्यः प्रयोगः भविष्यति यत् छत्रधारिणः आगच्छन्ति, छत्रिणः आगच्छन्ति। तथैव शारदा तनयः कथयति यत् लीला भाव इत्यादयः ये अलंकाराः सन्ति ते सात्विकाः न सन्ति, परन्तु क्षत्रिय न्याय द्वारा तेपि सात्विकाः भविष्यन्ति इति सः शारदा तनयः कथयति। भाव प्रकाश में जिस प्रकार छाताधारी लोग जा रहे हैं, ऐसा कहने से किसी व्यक्ति के पास छाता नहीं रहने पर भी उसे उसी समुदाय में मान लिया जाता है, उसी तरह लीला आदि को भी सात्विक अलंकार ही माना जाएगा। सः लिखति यौवने सत्वजा स्त्रीणाम अलंकारास्तु विंशति यत्र लीलादयो भावा यद्यपि स्युर्न सात्विका। देहात्मक सात्विक भाव देह धर्म के रूप में मनुष्यों में विद्यमान रहते हैं। वे ही उचित परिस्थिति पाकर काव्यों में अलंकार के रूप में उपस्थित हो जाते हैं। इनमें से कुछ भाव तो ऐसे होते हैं जो स्त्रियों और पुरुषों में समान रूप से होते हैं, किंतु उनका समुचित विकास हमें स्त्रियों में ही देखने को मिलता है। स्वाद स्त्रियों में तथा वीर रस के प्रसंग में पुरुषों में उनका समुचित परिपाक दृष्टिगत होता है। वस्तुतः गुणानां परिपाकः मुख्यतया वीर रसे जायते तथैव श्रृंगार रसे अलंकारणम्। पुनः स्त्रियों में भी इन अलंकारों का समुचित विकास तब होता है जब वे अपनी युवावस्था में विद्यमान रहते हैं। अतएव यौवनः अलंकारा दशरूपकार ने तो स्पष्ट रूप से इन अलंकारों को सत्वज की श्रेणी में ही रखा है। यौवने सत्वजा स्त्रीणाम अलंकारास्तु विंशति इति पूर्वमेव मया अस्माभिः दृष्टम्। आचार्य हेमचंद्र भी इसी तथ्य को स्वीकार करते हुए कहते हैं सत्वजा विंशति स्त्रीणाम अलंकारा। इस तरह यद्यपि नाट्य शास्त्रियों ने नायिका के इन अलंकारों को सात्विक अलंकार कहा है, किंतु नरसिंह कवि ने इन्हें श्रृंगार चेष्टा के नाम से अभिहित किया है। एवं श्रृंगार चेष्टा स्युः अष्टादश विधा स्मृता नंजराज यशोभूषण इति ग्रंथः अस्ति तत्रैव इसका उल्लेख अस्ति। यद्यपि अन्य नाट्य शास्त्रियों ने इन्हें सात्विक अलंकार कहा है, किंतु मोटे तौर पर देखा जाए तो ये श्रृंगार चेष्टा ही प्रतीत होते हैं, अलंकार नहीं होके ये श्रृंगार चेष्टा प्रतीत होते हैं। इस दृष्टि से भिक्षु पद्मश्री के द्वारा इन अलंकारों अथवा श्रृंगार चेष्टाओं को संभोग की भूमिका के रूप में उद्दिष्ट करना उपयुक्त ही कहा जाएगा।
नागर सर्वस्वस्य रचयिता अस्ति इक्षु पद्मश्री। सः यद्यपि कामशास्त्रस्य रचयिता अस्ति परन्तु सः इक्षु आसीत्, सः सन्यासी आसीत्। इत्थमेव वात्स्यायनः अपि सन्यासी आसीत्, सः गृहस्थः नासीत्। अन्येपि बहवः कामशास्त्रीय आचार्य अभवन्, ये भिक्षवः आसन्, साधवः आसन्, सन्यासिनः आसन्। अस्तु, भिक्षु पद्मश्री ने नागर सर्वस्व में 16 भावों, श्रृंगार, चेष्टाओं की संभोग की भूमिका के रूप में परिगणित किया है। वे है भेला, विच्छित्ति, विभोग, विरकिंचित, विभ्रम, लीला, विलास, भाव, विक्षेप, विविधित, मद, मुट्टाई, उत्तमित, मुग्धता, तपन और ललित। अस्य उल्लेखम हम कृतवान् अस्मि त्यजामि। आचार्य अभिनव गुप्तस्य रचना अभिनव भारती नाट्यशास्त्रस्य टीका, तस्य एका अन्या टीका प्रसिद्धा अस्ति ध्वन्यालोकोपरि, परन्तु तस्य उल्लेखम् अधुना अहं नाहं करोमि। अधुना यदा अभिनवगुप्तस्य नाम आगच्छति तदा चिन्तयतु यत् अभिनव भारत्याः उल्लेखः अस्ति। आचार्य अभिनवगुप्त 10 स्वाभाविक अलंकारों को संभोगानंतर भी भावित करने वाला मानते हैं तथा 7 अयत्नज अलंकारों को संभोग के प्राप्त नहीं होने पर भी भावित करने वाला मानते हैं। नरसिंह कवि ने श्रृंगार चेष्टा के रूप में अंशम किंचित त्यजामि। नरसिंह कवि ने श्रृंगार चेष्टा के रूप में नायिका के अलंकारों के 18 भेदों को स्वीकार किया है। सह अष्टादश भेदाम नाम परिगणन होकर होती। आचार्य भरत ने इन अलंकारों को तीन श्रेणियों में विभक्त करते हुए उनके 20 भेदों का परिगणन किया है। 20 अलंकारों में भाव, हाव और हेला अंगज या शरीरज अलंकार है। देहात्मक सत्व के भाव से हाव और हाव से हेला की उत्पत्ति होती है। सत्वेन भाव, भावेन हाव, हावेन च हेला, इत्थम त्रयः ये भेदा सन्ति ते क्रमशः उत्पद्यन्ते इति तत्र उल्लिखितमस्ति। अनेन प्रकारेण एतेषाम् उल्लेखं कृतवान् अस्मि। आचार्य धनंजय भी भरत मुनि की श्रेणी तथा भेदों को स्वीकार करते हुए अलंकारों के 20 भेद स्वीकार करते हैं। यस्य उल्लेखम अहम पूर्वं कृतवान्। अस्तु, नाट्य दर्पणकार रामचंद्र गुणचंद्र ने भरत मुनि द्वारा प्रतिपादित 20 अलंकारों को यथावत स्वीकार किया है। नाट्य दर्पण के अनुसार ये अलंकार स्त्रियों के यौवनस्थ धर्म है। यौवनजः अलंकार यौवनस्थ धर्म है। सह कथेति यौवनस्थ धर्म है। उन्होंने 3 अंगज तथा 10 स्वाभाविक धर्मों को क्रिया रूप यानी चेष्टा रूप स्वीकार किया है और उनके मतानुसार अन्य 7 धर्म स्त्रियों में प्रिय का संभोग होने पर बिना प्रयत्न के ही उत्पन्न हो जाते हैं। रामचंद्र गुणचंद्रेण यत् उक्तमस्ति तस्य विवेचनं विस्तरेण अस्ति। आचार्य हेमचंद्र ने भी 20 अलंकारों को परिगणित करते हुए उन सब का उल्लेख किया है। आचार्य शारदा तनय ने नायिका के 20 अलंकारों को 2 ही श्रेणियों में बांटा है। पहले को वे सात्विक मानते हैं, दूसरे को शरीरज मानते हैं। यद्यपि उन्होंने पहले ही सभी 20 अलंकारों को सात्विक कहा है, किंतु पुनः केवल 10 को सात्विक कहने का अभिप्राय यह है कि वे ये मानस मनोभाव अथवा मन आरंभानुभाव वाले हैं। ये मानस है, मनोभाव है, मन में उत्पन्न होने वाले। कामज जो होता है वह मनोभाव है। कामदेव जो वो मन में उत्पन्न होने वाला होता है, इसीलिए उसको मन आरंभानुभाव वाले हैं। और अन्य शरीर अथवा गात्रानुभाव वाले हैं। उनके अनुसार कुछ ये ऐसे है, उनका उल्लेख मैंने किया। बहुत योषित अलंकारों के संख्या परिगणन को समाप्त करते हुए शारदा तनय कहते हैं कि क्रीडित और केली को भी गात्रारंभानुभाव के अंतर्गत माना जा सकता है। शारदा तनय ने क्रीडित और केली को 20 अलंकारों के अतिरिक्त माना है।
इत्थम शारदातनयः द्वाविंशति योषित अलंकाराणाम उल्लेखम करोति। ऐसा प्रतीत होता है कि इस स्थान पर वे भोजराज से प्रभावित है। भोजराज श्रृंगार प्रकाश से रचयिता अथवा नव सुधाकर से रचयिता नहीं, सरस्वती कंठाभरण से रचयिता। रसायन सुधाकर से तो अस्ति सिंह भूपाल। भोजराज ने नायिका के अलंकारों को एक स्थान पर परिगणित नहीं किया है, फिर भी उनके ग्रंथ सरस्वती कंठाभरण के अवगाहन से स्पष्ट होता है कि वे स्त्रियों में असंख्य अलंकारों की कल्पना करते हैं। स कथयति यत् अलंकाराणां गणना कर्तुं न शक्यते, ते अलंकाराः असंख्याः भवन्ति। वे स्मृति, इच्छा और अयत्नज के रूप में मन, वाणी और शरीर में रहने वाले लीला आदि को उनका विलास स्वीकार करते हैं। इत्थं तेन विस्तरेण नायिकालंकाराणां भेदाः उक्ताः सन्ति। सागर नंदी ने अयत्नज अलंकारों को नायिकाओं का स्वभावज गुण कहा है। सागर नंदी नाटक सर्वस्व से रचयिता, नाटक लक्षण रत्न कोश से रचयिता स्त्री। तो सागर नंदी ने अयत्नज अलंकारों को नायिकाओं का स्वभावज गुण कहा है और नागर सर्वस्व से प्रभावित होकर, नागर सर्वस्व भिक्षु पद्मश्री तस्य रचयिता अस्ति, नागर सर्वस्व से प्रभावित होकर भाव को अलंकार नहीं माना है तथा नाट्य शास्त्र के अलंकारों के अतिरिक्त मद, तपन, मौग्य और विक्षेप को स्वीकार करते हुए स्वभावज गुण और चेष्टा अलंकारों को लेकर संख्या 23 कर दी है। इत्थम सह सागर नंदी अस्ति नाटक लक्षण रत्न कोशस्य रचयिता सह कथयति यत् योषित अलंकाराः त्रयोविंशतिः भवन्ति। विश्वनाथ महापात्र ने नायिकाओं के यौवनालंकारों की संख्या 28 मानी है। साहित्य दर्पणे विश्वनाथ महापात्र नायिकालंकाराणां विवेचनं करोति, सः कथयति यत् 28 अलंकाराः भवन्ति, जो सात्विक होते हैं। इनमें भाव, भाव और हेला ये 3 अंगज है। शोभा, कांति, दीप्ति, माधुरी, प्रगल्भता, औदार्य और धैर्य ये 7 अयत्नज है तथा लीला, विलास, विचित्ति, विभोग, तिलकिंचित, मोट्टायित, कुट्टमित, विभ्रम, ललित, मद, विवल, तपन, मौग्य, विक्षेप, कुतूहल, हसित, चकित और के लिए 18 स्वभावज अलंकार है। अनेन प्रकारेण सः 28 अलंकाराणाम् उल्लेखं करोति। इस प्रकार हम पाते हैं कि नायिकाओं के अलंकारों की संख्या के संबंध में काम शास्त्रकार तथा नाट्य शास्त्रकार विवादग्रस्त है। भिक्षु पद्मश्री ने 16 अलंकारों को संभोग की भूमिका कहा है। नरसिंह कवि ने उन्हें श्रृंगार चेष्टा कहते हुए 18 माना है। आचार्य भरत, धनंजय, हेमचंद, रूप गोस्वामी आदि ने शरीरज, अयत्न और स्वभावज के रूप में श्रेणीबद्ध करते हुए उनकी संख्या को 20 माना है। भोजराज और शारदा तनय ने उनकी संख्या 22 मानी है। सागर नंदी ने 23 तथा उत्कल देशीय विश्वनाथ महापात्र और जगन्नाथ मिश्र अपि उत्कल देशीय अस्ति, आधुनिक विंश शताब्दी अस्ति, तस्य कार्यं बहु उत्कृष्टमस्ति। जगन्नाथ मिश्र ने इस अलंकारों को 28 संख्या वाला माना है। पुनः इन अलंकारों के नाम निर्देश में भी विवाद दृष्टिगत होता है। अधुना एकः अन्यः विषयः तद विषये पूर्वं एकां घटनां श्रावयितुम् इच्छामि। अत्र यथा उल्लेखः आगतः अस्ति यत् केचन अलंकाराः शरीरजाः सन्ति, केचन अलंकाराः अयत्नजाः सन्ति, केचन च अलंकाराः स्वभावजाः सन्ति। शरीरजा शरीरे उत्पन्ना, पुनश्च अयत्नजा अर्थात यत्र
यत्नस्य आवश्यकता न भवति। तृतीया कोटिः अस्ति स्वभावजः इति। यदा अहम् अस्य लेखनं कर्तुं प्रवृत्तः आसम् तदा मनसि एकः प्रश्नः आगतः, अयत्नजः स्वभावजः द्वयोः मध्ये भेदः। यस्य आगमने यत्नस्य आवश्यकता न भवति, पुनश्च स्वभावजः स्वभावतः स्वाभाविक रूपेण यस्य प्राप्तिः भवति, तर्हि द्वयोः मध्ये भेदः कुत्र अस्ति? पुनः एकवारं कथयामि। अयत्नजः अर्थात यत्र येषाम् अलङ्काराणाम् आगमने यत्नस्य प्रयत्नस्य आवश्यकता न भवति, पुनश्च स्वभावजः अर्थात स्वाभाविक रीत्या स्वयमेव ये अलङ्काराः आगच्छन्ति, तर्हि अयत्नजः स्वभावजः द्वयोः मध्ये भेदः कुत्र अस्ति? एषः एव प्रश्नः मम मनसि आगतः। यथा उक्तवान् आसम् यत् एषः बृहत् ग्रन्थः अस्माकं चतुर्णां सम्मिलित रूपेण कृतः अस्ति, ग्रन्थः लिखितः अस्ति। तर्हि एषः प्रश्नः यदा मम मनसि आगतः तदा अहम् एतं विषयं चतुर्षु मध्ये स्थापितवान्। बहुकालपर्यन्तम् अस्माभिः श्रमः कृतः यत् अयत्नजः स्वभावजः तच्च इत्यनयोः मध्ये कः भेदः, परन्तु वयं चत्वारः अपि तस्य विवेचनं नैव कृतवन्तः। इत्थं सः विषयः अनुत्तरितः एव स्थापितः। तत्रैव अलाहाबाद मध्ये आनंद श्रीवास्तवस्य गृहे अस्य लेखनं जायमानम् आसीत्। ग्रीष्मकालः आसीत्। ग्रीष्मावकाशे वयं तत्र उपविष्टाः आसम्। तस्य गृहे तस्मिन्नपि समये सुविधा पर्याप्ता आसीत्। अस्माकं किं भवति स्म यत् दिवाकाले भोजनं कृत्वा किञ्चित् विश्रामः भवति स्म, अर्थात् किञ्चित् कालपर्यन्तं शयनं भवति स्म। पुनः उत्थाय चतुर्वादनतः चायादिकं कृत्वा तदनन्तरं पुनः लेखनादिकं भवति स्म। प्रायः 2 सार्धद्विवादने भोजनम् अभवत्। तावत् पर्यन्तं स्वभावजः अयत्नजः च द्वयोः मध्ये कः भेदः अस्ति इत्यस्य संशयस्य निराकरणं न जातमासीत्। भोजन काले अपि अस्माकं चर्चा प्रचलिता, परन्तु निष्कर्षः नागतः। शयन काले अकस्मात् यस्मिन् समये निद्रा आगता तस्मिन्नेव समये स्वप्ने मया एषः विषयः
स्पष्टीकृता आश्चर्यमस्ति इति सत्या घटना अस्ति यत् स्वप्ने मया मम चिन्तनं तु प्रचलत्येव तर्हि अवचेतने मस्तिष्के एषः प्रश्नः तु आसीदेव अतएव स्वप्ने मया अस्य उत्तरं प्राप्तम् तर्हि तस्मिन्नेव समये ते तु सर्वे स्वस्थानेषु शयनं कुर्वाणः आसन् अहं तु उत्थाय तस्मिन्नेव समये अस्य लेखनं कृतवान् किं लेखनं कृतवान् तदेव श्रावयामि एषः विषयः तस्मिन्नेव समये लिखितः आसीत् स्वप्ने यः विषयः आगतः आसीत् तस्य विवेचनं मया तस्मिन्नेव समये कृतम् एषः एकः अंशः एक पैराग्राफ मया तत्र लिखितम् आसीत् अस्तु उपर्युक्त विवेचन की तुलनात्मक समीक्षा करने पर हम पाते हैं कि नाट्य शास्त्र दश रूपक काव्यानुशासन नाट्य दर्पण तथा उज्ज्वल नीलमणि में उज्ज्वल नीलमणि अपनी रूप गोस्वामी ने अस्ति में 20 अलंकारों के नाम ग्रहण में पूरी तरह एक रूपता है। हाँ, नाट्य दर्पण में अंगज तथा स्वभावज अलंकारों को क्रिया रूप यानी चेष्टात्मक माना गया है और अयत्नज अलंकारों को पुरुषोपभोग के बाद उत्पन्न होने वाला देह धर्मात्मक माना गया है। सागर नंदी ने अयत्नज अलंकारों को नायिकाओं का स्वभावज गुण कहा है। सागर नंदी ने अयत्नज अलंकारों को नायिकाओं का स्वभावज गुण कहा है। अयत्न स्वभावज एक द्वयोः मध्ये भेदः तु न प्रतीयते। सागर नंदी अपि द्वयोः मध्ये भेदं न करोति। तर्हि सागर नंदी ने अयत्नज अलंकारों को नायिकाओं का स्वभावज गुण कहा है, किंतु अन्य नाट्य शास्त्रियों के लक्षण से उनके लक्षण में कोई अंतर नहीं है। सागर नंदी ने भाव को अलंकार नहीं माना है और मद तपन मौग्ध तथा विक्षेप को स्वीकार कर लिया है। साहित्य दर्पण तथा रसकल्पद्रुम अस्ति जगन्नाथ मिश्र से यस्मिन् विषये मुक्तवान् यत् जगन्नाथ मिश्र आधुनिके एव काले जातः अस्ति, विंश शताब्द्याम् एव सः जातः अस्ति। तस्य बृहत् कार्यमस्ति रसकल्पद्रुमः, बहु बृहत् कार्यमस्ति। तत्र बहवः विषयाः विवेचिताः सन्ति। तत्रत्यः एकः प्राध्यापकः मह्यं तत् पुस्तकं दत्तवान् अस्ति। तस्य प्रकाशनं उत्कल म्यूजियम उत्कल संग्रहालयतः अस्ति। भुवनेश्वर नगरे यः संग्रहालयः अस्ति तत्र बहवः ग्रन्थाः हस्तलेखरूपेण संस्कृतस्य सन्ति। तत्रैव एषः ग्रन्थः हस्तलिखितरूपेण आसीत्। संग्रहालयद्वारा एव एषः प्रकाशितः अस्ति। संग्रहालयद्वारा अनेके संस्कृतग्रन्थाः प्रकाशिताः सन्ति। तर्हि रसकल्पद्रुमः अस्ति। रसकल्पद्रुमे जगन्नाथ मिश्रेण विस्तरेण विषयाणां विवेचनं कृतमस्ति। अस्तु, साहित्य दर्पण तथा रसकल्पद्रुम में भारत के 20 अलंकारों को यथावत स्वीकार करने के अतिरिक्त 10 स्वभावज अलंकारों में अलग से 8 अलंकारों को जोड़ दिया गया है। इत्थम अष्टाविंशति अलंकारा। भाव प्रकाशन में नाट्य शास्त्र के अंगज तथा अयत्नज अलंकारों को सात्विक अथवा मन आरंभानुभाव माना गया है तथा स्वभावज अलंकारों को शरीरज अथवा गात्रारंभानुभाव के रूप में अभिहित किया गया है। इन 20 अलंकारों के अतिरिक्त
क्रीडित और केली को भी अलग से अलंकार माना गया है। सरस्वती कंठाभरण में भी भाव प्रकाशन की तरह ही 22 अलंकार माने गए हैं किंतु उनके नामोल्लेख में अंतर है। नाट्य शास्त्र के 10 स्वभावज अलंकारों में क्रीडित और केली को जोड़कर स्वभावज के 12 भेद माने गए हैं। नाट्य शास्त्र के 3 अंगज अलंकारों को सरस्वती कंठाभरण भोजराजस्य में चेष्टा के अंतर्गत रखते हुए व्याज, विश्रम्भण, चाटु, प्रेमाभिसंधान, परिहास, कुतूहल और चकित को अलंकारों के अंतर्गत परिकल्पित किया गया है। इस तरह यद्यपि भाव प्रकाशन तथा सरस्वती कंठाभरण दोनों में 22 भेद माने गए हैं किंतु उनके नामों में कुछ अंतर भी है। नंदराज यशोभूषण में नरसिंह कवि केवल 18 भेद माने गए हैं जिन्हें श्रृंगार चेष्टा कहा गया है किंतु उनका विभाजन नहीं किया गया है। इसमें शोभा, कांति, दीप्ति, प्रागल्भ्य, औदार्य को स्वीकार नहीं किया गया है तथा कुतूहल, चकित और हास को जोड़ दिया गया है। नागर सर्वस्व में केवल 16 अंगारों को ही मानते हुए उन्हें संभोग की भूमिका कहा गया है। नाट्य शास्त्र में भाव, शोभा, कांति, दीप्ति, माधुरी, प्रागल्भ्य, औदार्य तथा धैर्य को इसमें स्वीकार नहीं किया गया है और अलग से विक्षेप, मद, मुग्धता और तपन को जोड़ दिया गया है। विभिन्न नाट्य शास्त्रीय ग्रंथों के विहित को नागर सर्वस्व, नाटक लक्षण रत्नकोश और उज्ज्वल नीलमणि में विकृत नाम से अभिहित किया गया है। अस्य वाचनम अहम करोमि एतदर्थम यत् भवन्तः अपि शोधकार्ये यदि प्रवृत्ता भविष्यन्ति तदा अनेनैव प्रकारेण तुलनात्मकं विवेचनं करणीयं भवति। कस्यापि यदि भवन्तः विवेचनं कुर्वन्ति तदा अनेकेषां सिद्धान्तानां पूर्णतया विश्लेषणं करणीयं भवति। तदनन्तरं स्वाभिप्रायः तत्र प्रकटनीयः भवति। अस्तु, अग्रे अस्ति नायिकाओं के 20, 22 अथवा 28 आदि अलंकारों को अधिकांश शास्त्रकारों ने अंगज अर्थात शरीरज, अयत्नज तथा स्वभावज के भेद से 3 तरह का प्रतिपादित किया है किंतु किसी भी आचार्य ने अधुना मम विषय किंतु किसी भी आचार्य ने इस प्रकार के भेद के औचित्य का प्रतिपादन नहीं किया है। क्यों आखिर अयत्रज है और क्यों आखिर स्वभावज है? भाव, हाव और हेला ये 3 अलंकार विशेषतया अंग में होने वाले हैं, अतः इन्हें अंगज कहना तो सार्थक है किंतु अयत्नज तथा स्वभावज में क्या पार्थक्य है, यह विचारणीय प्रश्न है। ऐसा एवं मम स्वप्ने आगतः आसीत्। अधुना तस्य विवरणम्। अयत्नज शब्द नए समास होकर बना है जिस कारण इसका अर्थ होगा बिना यत्न किए हुए। अयत्नज नायिका अथवा नायक के वैसे अलंकार जो बिना किसी यत्न के सहज ही उनमें प्राप्त हो जाएं, यत्नज कहे जाएंगे। किंतु स्वभावज अलंकार वह अलंकार होगा जो किसी विशिष्ट प्रकार की नायिका के स्वभाव के अनुसार परिवर्तित होगा। अयत्नज इत्यत्र विना यत्नेन ये अलंकारा स्वयमेव आगच्छन्ति। स्वभावजः अलंकारा ते भविष्यन्ति। ये अलंकारा तस्य तस्य यह स्वभाव अस्ति स्वभावानुसारं तत्र तत्र परिवर्तनं जायते। अतएव अयत्नजतः भेदः अस्ति। पुनः एक बार हम कथयामि। स्वभावज अलंकार वह अलंकार होगा जो किसी विशिष्ट प्रकार की नायिका के स्वभाव के अनुसार परिवर्तित होगा। इस तरह अयत्नज और स्वभावज दोनों प्रकार के अलंकारों में ऊपरी तौर पर भले ही पार्थक्य दृष्टिगोचर नहीं होता हो
यद्यपि तत्र भेदः न प्रतीयते, किंतु इनमें सूक्ष्म अंतर अवश्य ही विद्यमान है। शोभा, कांति, दीप्ति आदि नायिकाओं अथवा नायकों के अयत्नज अलंकार माने गए हैं। एते अयत्नजा अलंकार सन्ति। ये अलंकार ऐसे अलंकार हैं जो उनमें बिना किसी यत्न के सहज ही उपलब्ध होते हैं, किंतु लीला, विलास, विच्छित्ति आदि ऐसे अलंकार होते हैं जो नायिकाओं के स्वभाव के अनुसार उनमें उपस्थित होते हैं। अतएव नायिका नाम यथा स्वभाव भवति तथा एते अलंकाराः उत्पद्यन्ते, अतएव एते अयत्नजा न सन्ति, स्वभावजाः सन्ति। अतएव अयत्नज स्वभावजयोः मध्ये एषः भेदः आगच्छति। इस तरह अयत्नज तथा स्वभावज अलंकारों में पार्थक्य स्पष्ट है। पश्चात नाट्य दर्पणकार ने 3 अंगज तथा 10 स्वभावज अलंकारों को चेष्टात्मक माना है तथा अन्य 7 अयत्न अलंकारों को भीतरी व्यापार के बिना ही देह धर्म रूप वाला मानना है और उन्हें पुरुष का उपभोग हो जाने के बाद उद्भूत होने वाला बताया है। तथा परे सप्त यत्नम अंतः परिस्पंदम बिना देह धर्म रूपा पुरुषोपभोगे सति भवंती पूर्वे तो चेष्टात्मका। इस तरह नाट्य दर्पणकार ने स्वभाव तथा यत्न के बीच पार्थक्य दिखलाने का प्रयत्न किया है, परंतु स्पष्ट नहीं किया है। अनेन प्रकारेण मया अस्य विवेचनं कृतमस्ति यत् स्वभावज पुनश्च अयत्नज द्वयोः मध्ये कः भेदः अस्ति। भवतु नाम तर्हि इत्थं त्रयः अलङ्काराः दशरूपकारानुसारं त्रयः अलङ्काराः देहजा, शरीरजा अथवा अंगजा सन्ति, सप्त च अलङ्काराः अयत्नजा सन्ति, 10 च अलङ्काराः स्वभावजाः सन्ति। एते नायिका अलङ्काराः सन्ति। नायिका स्वेव योषिद अलङ्काराः, स्त्रीस्वेव एते अलङ्काराः भवन्ति। पुनश्च युवावस्थायां भवन्ति, यौवनावस्थायामेव एते अलङ्काराः भवन्ति इति शास्त्रकारैः विवेचितम् अस्ति। नाट्य शास्त्रियों ने नायिका के विविध अलंकारों में से भाव, हाव और हेला को अंगज अथवा शरीरज माना है। भिक्षु पद्मश्री ने इनमें भी भाव को परिगणित नहीं किया है। इन अंगज अलंकारों के परस्पर संबंध को अभिव्यक्त करते हुए आचार्य भरत ने कहा है कि भरत है तस्मिन् विषये किं करोति कथयति भरत मुने, अर्थात नाट्य शास्त्रे स कथयति यत् देहात्मकता ही सत्व है। देहात्मकता एवं सत्व, सत्व से ही भाव की उत्पत्ति होती है और फिर क्रमशः उसी से हाव और हेला का उद्भव होता है। ये तीनों जो सत्व के ही विविध रूप हैं, एक दूसरे से उत्पन्न होते हुए भी शरीर की प्राकृतिक स्थिति से संबद्ध रहते हैं। शरीरस्य प्राकृतिकी या स्थिति भवति तया स्थित्या एते अलंकाराः संबद्धाः भवन्ति इति भरत मुनि प्रतिपादयति। नाट्य शास्त्र की उपयुक्त कारिका मया दत्ताः सन्ति। नाट्य शास्त्र की उपयुक्त कारिकाओं के देहात्मकम भवेत् सत्वम को व्याख्यायित करते हुए आचार्य अभिनव गुप्त ने लिखा है, शरीर स्वभावम तावत् सत्वम संभाव्यते उत्तम शरीरताम प्राप्तम इत्यर्थः। अर्थात शरीर स्वभावम तावत् सत्वम, शरीरस्य यत् स्वभावम तदेव सत्वम इति संभाव्यते उत्तम शरीरताम प्राप्तम इत्यर्थः। संभाव्यते एतादृशी संभावना क्रियते यत् उत्तम शरीरेषु अर्थात युवावस्थायां यदा शरीरे उत्तमता विद्यमाना भवति तस्मिन् समये एताः उत्पन्नाः भवन्ति। ततो भावः ततोपि भावः तस्मादपि हेला। अतएव पूर्वं भावः आगच्छति, भावानन्तरं भावः आगच्छति, भावानन्तरं च हेला आगच्छति। वस्तुतः अधुना पर्यन्तम् अस्माभिः
एतेषां लक्षणं न ज्ञातमस्ति, अतएव काठिन्यम् अस्ति, अतएव न ज्ञायते, परन्तु तस्य विवेचनम् अग्रे अस्ति। एवं तीव्रतर सत्त्वे देहवेव, अतएव देहे एव एते विराजमानाः भवन्ति, अतएव सत्त्वरूपेण एते देहे विराजमानाः भवन्ति इति अभिनवभारत्याम् अभिनवगुप्तः प्रतिपादयति। इत्थम् तत्र मया विवेचनं कृतमस्ति यत् नायिकालङ्काराः केन प्रकारेण भवन्ति। अधुना एकः अन्यः विषयः अपि अत्र विवेच्यः अस्ति। समयः प्रायः न्यूनः अस्ति, अतएव एतेषां सर्वेषां नामोल्लेखादिकं कृत्वा तस्य विवेचनं न करिष्यामि। पुनश्च द्वितीया वार्ता एषा अपि अस्ति यत् एतेषाम् उल्लेखं 20 अलङ्काराणां विवेचनं यदि वयं करिष्यामः तदा समयस्य बहु आवश्यकता भविष्यति। अतएव केचन एव अलङ्काराः अस्माभिः विवेच्याः भविष्यन्ति, परन्तु अद्य तेषां विवेचनं नैव करोमि। वस्तुतः एकः अन्यः विषयः अस्ति अत्र उल्लेख्य, तस्य उल्लेखं कर्तुम् इच्छामि। नायकेषु गुणाः उक्ताः सन्ति, परन्तु नायिकासु अलङ्काराः उक्ताः सन्ति। कथं न नायिकासु गुणाः, कथं न अलङ्कारे नायकेषु अलङ्काराः। वस्तुतः नायकेषु अलङ्काराः भवन्ति। केचन शास्त्रकाराः नायकेषु अलङ्काराः भवेयुः इत्यस्य विवेचनं कृतवन्तः सन्ति। पुनश्च तत्र अनेके शास्त्रकाराः सन्ति, तेषु साहित्यदर्पणे विस्तरेण नायकानाम् अलङ्काराणाम् उल्लेखः अस्ति। परन्तु तत्र साहित्यदर्पणे अपि नायिकानाम् 28 अलङ्काराणां विवेचनम् अस्ति, परन्तु नायकानां केवलं 20 अलङ्काराणां विवेचनम् अस्ति। अर्थात् तत्र 28 अलङ्काराः नायकेषु न भवन्ति, नायिकासु अलङ्काराः अधिकाः भवन्ति, परन्तु नायकेषु अलङ्काराः न्यूनाः भवन्ति। केचन तु शास्त्रकाराः इत्थं कथयन्ति यत् नायकेषु अलङ्काराः न भवन्ति। वस्तुतः नायकेषु गुणस्य आवश्यकता भवति, अलङ्कारस्य आवश्यकता न भवति। परन्तु अनेके शास्त्रकाराः उक्तवन्तः सन्ति न, नायकेष्वपि अलङ्काराः भवेयुः। अतएव विश्वनाथ महापात्रः साहित्यदर्पणे विस्तरेण नायकेषु 20 अलङ्काराणां विवेचनं कृतवान् अस्ति। अत्र एकः विषयः आगच्छति यत् गुणालङ्कारयोः कः भेदः। अत्र केचन शास्त्रकाराः एतादृशाः अपि सन्ति ये कथयन्ति यत् द्वयोः मध्ये भेदः भवति न। तस्य विवेचनमपि मया अग्रे विस्तरेण कृतमस्ति। तस्यैव केवलम् उल्लेखमात्रम् अत्र अधुना करोमि यत् के गुणाः भवन्ति, के च अलङ्काराः। वस्तुतः गुणाः अपि शरीरम् अस्ति तदा तु गुणाः अपि भविष्यन्ति, अलङ्काराः अपि भविष्यन्ति। भवतु नाम तत्र शरीरजाः गुणाः अलङ्काराः त्रिविधाः भवन्ति। स्वभावजाः
सप्त भवन्ति अयत्नजाः सप्त भवन्ति स्वभावजाः च दश भवन्ति परन्तु आहत्य सर्वे एते अलङ्काराः तु शरीरे एव भवन्ति। अतएव नाट्यदर्पणकारः देहात्मे देहे एतेषां स्थितिं स्वीकरोति, तत्र विवादः नास्ति। अतएव अलङ्काराः अपि देहे एव शरीरे एव, गुणाः अपि शरीरे एव, तर्हि कथं भेदः? अतएव केचन शास्त्रकाराः कथयन्ति यत् न द्वयोः मध्ये भेदः नास्ति, द्वयोः प्राप्तिः तु वयं देहे एव कुर्मः, अतएव देहजाः अलङ्काराः अपि सन्ति, गुणाः अपि सन्ति। परन्तु वस्तुतः भेदः अस्ति। यथा काव्यगुणानां पार्थक्यम् अस्ति काव्यालङ्कारैः सह, तथैव अत्रापि नायकेषु ये गुणाः भवन्ति, नायकेषु ये अलङ्काराः भवन्ति अथवा नायिकासु ये अलङ्काराः भवन्ति, तत्र द्वयोः मध्ये भेदः अस्ति। अस्य प्रतिपादनं वयं तथैव करिष्यामः यथा काव्यगुणस्य काव्यालङ्कारस्य च मध्ये भेदः क्रियते। कोऽपि कथयेत् यत् गुणालङ्कारयोः कः भेदः? सामान्यतया काव्यगुणे गुणाः सन्ति, काव्यालङ्काराः सन्ति, द्वयोः मध्ये कः? कोऽपि वदिष्यति? महोदयः, अस्तु, काव्यप्रकाशे उक्तमस्ति महोदय, ये रसस्याङ्गिनो धर्माः शौर्यादयो आत्मनः उत्कर्षहेतवस्ते स्युः अचलस्थितयो गुणाः। ज्ञानरञ्जन स्मरति। अधुना तु अन्येपि ज्ञातवन्तः, स्मरणे सर्वेषां जातमस्ति। अस्तु, पुनः कार्यविषये कुर्वन्ति तं संतं येन द्वारेण जातचित् हारादिवत् अलङ्कारस्तेनो तथैव अस्ति। किञ्चित् हारादिवत् अलङ्कारास्ते अनुप्रासो उपमादयः। उपमादयः, हाँ हाँ आमाम्। अत्रापि अस्ति शोभाकरान् धर्मान् अलङ्कारं प्रचक्षते। काव्यशोभाकरान् धर्मान् अलङ्कारं प्रचक्षते, हाँ इत्यपि अस्ति। तत्र सः वदति मम्मटतः पूर्वं ते जाताः सन्ति, नाम विस्मरामि अधुना। काव्यशोभाकरान् धर्मान् अलङ्कारं प्रचक्षते, एषः भामा वदति। जी, भावस्य जी बहुत कस्यापि। तर्हि इत्थं गुणाः के सन्ति? ये रसस्याङ्गिनो धर्मः, गुणाः रसस्य अंगी धर्माः उक्ताः सन्ति। अतएव तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इत्यत्र मम्मटेन रसतत्त्वस्य विवेचनं न कृतमस्ति। साक्षात्कारादिषु ये अधुना नूतनाः सन्ति तेषां कृते अहं कथयामि यत् साक्षात्कारादिषु एषः प्रश्नः वारं आगच्छति। ये आगच्छन्ति साक्षात्कार निमित्तं तेभ्यः एषः प्रश्नः जायते यत् किं मम्मटः रसं न स्वीकरोति। तददोषौ शब्दार्थौ सगुणा वर्णलङ्कृति पुनः क्वापि। काव्यं शब्दार्थौ काव्यम् इति, तत् शब्दार्थौ इत्यत्र विशेषण रूपेण अस्ति। अदोषौ सगुणौ सालङ्कारौ अपि कथयतु, तर्हि किं सरसौ न भवेत्? किं मम्मटः रसस्य
स्वीकरणं न करोति? वस्तुतः सः करोति। यदा गुणस्य उल्लेखं करोति, गुणानाम् उल्लेखः जातः, तर्हि गुणाः तु रसस्य धर्माः सन्ति। अतः एव यदि सः मम्मटः सगुणौ इति कथयति, तेन अस्य स्पष्टीकरणं जायते यत् सः रसमपि स्वीकरोत्येव। यतोहि गुणाः के सन् भवन्ति? ये रसस्याङ्गिनो धर्माः, रसस्य अङ्गिनः धर्माः भवन्ति। अतः एव यदि गुणः आगतः तर्हि रसः न आगमिष्यति, तर्हि तस्य अङ्गिधर्मः कथं भविष्यति? अतः एव यद्यपि सः रसस्य उल्लेखं न करोति, परन्तु गुणस्य उल्लेखं करोति। अतः एव तत्र रसस्यापि उल्लेखः जातः एव। अतः एव साक्षात्कारादिषु एषः प्रश्नः आगच्छति, यत् किं सः मम्मटः रसस्य उल्लेखं न करोति, रसं न स्वीकरोति किं? सरसौ इति कथं न उक्तवान्? तत्र तस्य उत्तरम् अस्ति यत् वस्तुतः तत्र सः गुणस्य उल्लेखः कृतवान् अस्ति। अतः एव गुणे रसाः भवन्ति, रसे एव गुणाः भवन्ति। अतः एव रसस्य तु नाम स्वयमेव आगतम्। अद्भुतं। तर्हि ये रसस्याङ्गिनो धर्माः शौर्यादय इवात्मनः, एते गुणाः सन्ति। परन्तु काव्य शोभाकरान् धर्मान्, काव्यस्य शोभादायकाः ये विषयाः भवन्ति, ते अलङ्काराः सन्ति। अतः एव द्वयोः मध्ये भेदः अस्ति। तथैव अत्रापि नायकेषु गुणाः, नायकेषु अलङ्काराः अथवा नायिकासु अलङ्काराः, द्वयोः मध्ये भेदः विराजते एव। अतः एव नायिकासु अलङ्काराणाम् उल्लेखः अस्ति, नायकेषु गुणानाम् उल्लेखः अस्ति। भवतु नाम अद्य एतावदेव। पुनः अग्रे केचन अलङ्काराणां विवेचनं भविष्यति। महोदयः, अहम् एकं प्रश्नं प्रष्टुम् इच्छामि। भवद्भिरुक्तं भाव हाव हेला, तर्हि भाव हाव हेलासु मध्ये कः भेदः, के सन्ति एते? अस्य विवेचनं श्वः भविष्यति। अहं तु उक्तवान् एव, यतोहि अधुना पर्यन्तम् अस्य विवेचनं न जातमस्ति। अतः एव स्पष्टता न भविष्यति यत् अत्र उल्लेखः बारम्बारम् आगतः, तर्हि तस्य भेद, तेषु भेदः कः? वस्तुतः तस्य विवेचनं भविष्यति अग्रे। अस्तु महोदय। अतः अधुना बहु सामान्यतया कर्तुं न शक्यते। अतः एव महोदय नमो नमः। रामाचल अत्र नायिकालङ्कारः, भवद्भिरुक्तं नायकालङ्कारः अपि केचन वदन्ति। अहं चिन्तयामि अत्र यदि सामान्य अलङ्काराः ये वर्तन्ते, रूपकादि, एते काव्य अलङ्काराः सन्ति किम्? नाट्यालङ्कारः तो एते तत्र न गच्छन्ति। एते नायिकालङ्कारेषु, नायकालङ्कार मध्ये एते उपयोगः न भवति। भरते न एते अलङ्काराः नाट्यालङ्काराः उक्ताः सन्ति, काव्यालङ्काराः न। अतः एव सः नाट्यालङ्काररूपेण भिन्नतया उल्लेखं करोति, काव्यालङ्काररूपेण भिन्नतया उल्लेखं करोति। अतः एव नाट्य समीचीनम् अस्तु। महोदय, योषित शब्दस्य को अर्थः भवति? योषित, योषित अर्थात स्त्री, नारी। योषित नारी। और अत्र योषित अलङ्कार। सत्तु शब्दस्य को अर्थः? सत्तु शब्दस्य उल्लेखं तु अहं विस्तरेण ह्यः कृतवान् आसम्। अधुना समयः नास्ति। अधुना पुनः अपरस्मिन् दिवसे तं दृष्ट्वा विस्तरेण यदि आवश्यकता भविष्यति तर्हि तस्य उल्लेखं करिष्यामि। तो भवान् स्मारयिष्यति।
अस्तु, अन्यः कोऽपि? अद्य तु 18 जनाः आगताः। आं महोदय। ह्यः कथं जनाः नागताः सन्? 9-10 जनाः आसन् अद्य। 9-10 जनाः। परन्तु ह्यः तु केवलं 14 एव आसन्। तथापि जनानां संख्या अपक्षीयमाना आसीत्। अस्तु, शान्तिपाठं करोतु। आं महोदय। हिमांशुकुमार महोदयः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। नमो नमः महोदय। दुःख भाग भवेत्। पुनः शान्ति कालभ्यः अस्ति। पवन करे शोर, तत्र दन्त सब अस्ति। बारं बारं पवन करे शोर, परंतु सुधीर नहीं शोर नहीं, शोर शोर। तर्हि अत्र शान्तिः अस्ति, शान्तिः नास्ति। कालभ्यः अहम् उक्तवान् आसम् यत् त्रयाणां स इत्येतेषां शुद्धम् उच्चारणं कथं भवेत् एतदर्थं चष इति तालव्यः आगमिष्यति, टष टष इति कथयतु मूर्धन्य स इत्यस्य उच्चारणं भविष्यति, टस तस इति दन्त स इत्यस्य उच्चारणं भविष्यति। अतएव शान्तिः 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 न शान्तिः शान्तिः शान्तिः। अभवत्? भवतु। स्वामी लाभ। नमो नमः प्रणमामि महोदय। आचार्य। नमो नमः महोदय। प्रणमामि गुरुजी। नमो नमः महोदय।